सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते सीदन्ति मम गात्राणि सीदन्ति मम गात्राणि सीदन्ति मम गात्राणि सीदन्ति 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 गात्राणि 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 सीदन्ति मम गात्राणि सीदन्ति मम गात्राणि सीदन्ति मम गात्राणि मुखं च परिशुष्यति मुखं च परिशुष्यति मुखं च परिशुष्यति मुखं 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 परिशुष्यति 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 मुखं च परिशुष्यति मुखं च परिशुष्यति मुखं च परिशुष्यति सीदन्ति मम गात्राणि मुखं च परिशुष्यति सीदन्ति मम गात्राणि मुखं च परिशुष्यति सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे वेपतुश्च शरीरे मे वेपतुश्च शरीरे मे वेपतुश्च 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 शरीरे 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 वेपतुश्च शरीरे मे वेपतुश्च शरीरे मे वेपतुश्च शरीरे मे रोमहर्षश्च जायते रोमहर्षश्च जायते रोमहर्षश्च जायते वेपतुश्च शरीरे मे रोमहर्षश्च जायते वेपतुश्च शरीरे मे रोमहर्षश्च जायते वेपतुश्च शरीरे मे रोमहर्षश्च जायते सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते।